सर्वस्कृते नमो नमः। अहं डॉक्टर राजकुमारः। अद्य संस्कृतशौर्यम् अनुसन्धानतः संस्कृतशौर्यम् अनुसन्धान संस्थान वाराणसीतः अद्य व्याख्यानस्य ई कान्फ्रेन्स् अस्ति। व्याख्यानस्य अद्य 8 दिनाङ्कः अस्ति। व्याख्यानम् अभवत्। तस्य व्याख्यानस्य विषयः अस्ति राष्ट्रीय शिक्षा नीति 2020 के संदर्भ में भारतीय ज्ञान परंपरा इति अस्ति। अद्य कार्यक्रमस्य विशिष्ट वक्ता अस्ति आदरणीय महोदयः डॉक्टर कुमार बागेवाड़ीमठः। भवान् सहायक आचार्य शिक्षा विभागः शिक्षा संकाय राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतितः। महोदयः इदानीं षड् पुस्तकानि 70 शोधपत्रमस्ति। महोदयस्य विभागस्य अन्ये दायित्वमस्ति NCERT भाषा सदस्यः अस्ति, संस्कृतभारत्याः कार्यकर्ता अस्ति और सम्यक् संस्कृतभारत्याः कार्यक्रम सम्यक् रूपेण आन्ध्रप्रदेशतः चालयति और सर्वे जानाति सम्यक् रूपेण। और संस्कृत शिक्षण मध्ये किं नूतन कार्यं करोमि सर्वे जानाति। महोदयस्य आदरणीय अहं संयोजकतः हार्दिक स्वागतम् अभिनन्दनं करोमि। कार्यक्रमस्य अध्यक्षः प्रोफेसर नीलाभ तिवारी गुरुवरस्य पक्षतः अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। संस्कृतशौर्यम् अनुसन्धान संस्थान सदस्यतः अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। कार्यक्रमस्य वक्ता अस्ति सर्वे वक्तातः अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। यथा वक्ता नास्ति तत् कार्यक्रमः सम्यक् न भवति, कार्यक्रमः न चलति। अतः श्रोता अस्ति, श्रोतातं हार्दिक स्वागतम् अभिनन्दनं करोमि। आगच्छतु महोदयस्य मुखारविन्दतः अद्य व्याख्यानस्य अहं शृणोमि। अद्य व्याख्यानस्य विषयः अस्ति राष्ट्रीय शिक्षा नीति भारतीय जीवन पद्धतिश्च। आगच्छतु महोदयस्य मुखारविन्दतः अहं व्याख्यानं सर्वे व्याख्यानं शृण्वन्ति। धन्यवादः। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। सर्वेभ्यः भूयो भूयः नमांसि। संस्कृत शौर्यम् अनुसंधान संस्थानं वाराणसी इति या संस्था अस्माकं सर्वेषां कृते बहु उपयोगिनी संस्था वर्तते। या च संस्था भारतीयतायाः एवं संस्कृतस्य पुनरुज्जीवनाय निरन्तरं कार्यं करोति। इयं संस्था अस्याः संस्थायाः लक्ष्यमपि तदेव अस्ति यच्च संस्कृतस्य पुनरुत्थानम् एवं एकेपि विषयविशेषज्ञाः भवन्ति, तेषां ग्रहणं तेषां प्राप्तिः तद्वारा जनानां पर्यन्तं ये सामाजिकाः ये जनाः संस्कृत अनुरागिणः ये च सन्ति तेषां पर्यन्तमपि संस्कृतं यथा गच्छेत्, अनन्तरं संस्कृते विद्यमान विषयाः यथा गच्छेयुः, संस्कृतस्य ज्ञानपरम्परा यथा गृहं गृहं गच्छेत्, तदर्थं नित्यम् अहर्निशं यतते इयं संस्था। अस्याः संस्थायाः अत्र डॉक्टर राजकुमार महोदयाः अत्र उपस्थिताः सन्ति। एते अस्मान् आहूतवन्तः, तेभ्यः भूयो भूयः धन्यवादाः। एवं आचार्याः नीलभ तिवारी महोदयाः एतेपि पूर्वं गतसप्ताहे एव मिलितवन्तः ऑनलाइन कॉन्फरेंस मध्ये। तदा AI टूल्स विषये मम भाषणम् आसीत् भोपाल नगरे। एवं
एते सर्वदा माम् आह्वयन्तः भवन्ति, अतः अहं कृतज्ञोऽहम्। अधुना विषयं प्रति प्रविशामः। सर्वेभ्यः अत्र ये केऽपि श्रोतारः सन्ति, श्रोतृगणेभ्यः अपि धन्यवादाः। एवं राष्ट्रिय शिक्षा नीतिः 2020 यदस्ति, अत्र बहवः विचाराः उक्ताः सन्ति। प्रप्रथमं तावत् वक्तुमिच्छामि, एषा शिक्षानीतिः या अस्ति, सा शिक्षानीतिः सम्पूर्णतया भारतीयतां पुनः आनेतुमेव इयं शिक्षानीतिः वर्तते। यतः शिक्षानीतिं यदा वयं पठामः, तत्र सर्वत्रापि प्रायः 100% भारतीयताम् अस्मदीयतां पुनः लोकाय प्रदर्शयितुम् अत्र प्रयासं करोति एषा नीतिः। विशेषरूपेण एषा नीतिः या अस्ति, भाषा विषयक नीतिः इत्यपि वक्तुं शक्यते। अस्यां नीतौ भाषा विषये अत्यधिकं महत्त्वं दत्तमस्ति। तत्रापि भारतीयतायाः विषये यदहम् उक्तवान्, तत्र नैके विचाराः आगताः सन्ति, बहुत्र वयं श्रुतवन्तः अपि स्याम। ये च विचाराः IKS इति इंडियन नॉलेज सिस्टम भारतीय ज्ञान परंपरा इति वा वयम् अनेन माध्यमेन श्रुतवन्तः एव स्याम। इदानीं भारतीय ज्ञान परंपरा इत्युक्ते समग्र भारतदेशे सर्वत्र शालायां, महाविद्यालये, विद्यालये, विश्वविद्यालये सर्वत्रापि एषः प्रकल्पः प्रचलति। सेमिनार्स् भवन्ति, विविध कार्यशालाः जायन्ते। कुतः एवं IKS कुतः आगतं, किमर्थम् आगतम् इति चेत् भारतीयतां पुनः शिक्षणे आनेतुमेव शिक्षा नीतिः एषा आगता अस्ति। तत्र मम विषयः अस्ति भारतीय जीवन पद्धतिः इति। पश्यन्तु कीदृशं सुन्दरमस्ति शिक्षानीतिः। एतादृशी शिक्षानीतिः प्रायः अग्रे भविष्यति वा न वा, अथवा इतः पूर्वमपि आसीत् वा न वा। बहवः जनाः वदन्ति तत्र संस्कृतस्य स्थानं कुत्र अस्ति, संस्कृतस्य स्थानं नास्ति इत्यादि बहवः चर्चां कुर्वन्ति। परं वस्तुतः भारतीय शिक्षा राष्ट्रिय शिक्षा नीतौ कस्याः अपि भाषायाः कृते इदम् इत्थम् इति कुत्रापि नोक्तम्। सामान्यरूपेण मातृभाषा प्रारम्भिकस्तरे भवेत् इति उक्तवन्तः। तद्विहाय सर्वाः अपि भाषाः पठितुं शक्यन्ते यदि छात्राः इच्छन्ति, यदि अध्यापकाः पाठयितुं समर्थाः सन्ति, यदि पेरेंट्स् इच्छन्ति, अभिभावकाः इच्छन्ति, तर्हि या कापि वा भाषा भवतु, भारतीय भाषा पठितुं पाठयितुं च शक्या इत्येव उक्ता अस्ति। अतः तत्र संस्कृतस्य उपरि कुठाराघातः जातः इत्यादि कल्पनं प्रायः न करणीयमिति मम भाति। यतः कामपि भाषां निर्दिश्य एषा एव भाषा भवेत् इति उच्यते, तर्हि संघर्षाः जायन्ते। अन्य भाषाणां का स्थितिः इति विषयः भवति। अतः अत्र तथा वस्तुतः नास्ति। परं ये संस्कृतज्ञाः सन्ति तेषां भूमिका अतीव महती वर्तते। इदानीं संस्कृतज्ञाः जनेषु जागरणम् आनेयुः। यतः IKS इत्यादि यदस्ति सम्पूर्ण भारतीयतामेव आनेतुमस्ति। भारतीयता कुत्र अस्ति, भारतीय ज्ञानं कुत्र अस्ति, सर्वमपि निहितमस्ति भारतीय जीवन पद्धतौ। भारतीय जीवन पद्धतिः, भारतीय जीवन शैली एषा सर्वा अपि तत्र भारतीय ज्ञान परंपरां
अंतर्निहाय उपविष्टा अस्ति। यतः सर्वस्यापि देशस्य एका विशिष्टा शैली भवति, विशिष्टं ज्ञानं भवति, तस्यैव देशस्य इतिहासः भवति। सो अस्माकं भारतस्य इतिहासं पश्यामः चेत् अथवा भारतस्य इतिहासं शृणुमः चेत् कदाचित् अस्माकं रोमहर्षः जायते, यच्च समग्र पृथिव्यां समग्रायां पृथिव्यामेव यत्र जनाः जीवनं न आरब्धवन्तः, यत्र जनानां वस्त्रधारणमपि जनाः न जानन्ति स्म, तादृश सन्दर्भे भारतम् एकमेव राष्ट्रमासीत् यत्र भारत ज्ञानम् अत्यन्तम् उत्कृष्टशिखरं प्रतिगतमासीत्। तादृश ज्ञान परंपरा भारतस्य अस्ति। सा च ज्ञान परंपरा कुत्र गता इति चेत् ज्ञान परंपरा प्रत्येकमपि जनस्य गृहे स्थिता, प्रत्येकं जनस्य आचरणे आगता। संस्कृतिः या अस्ति सा तस्यां संस्कृतौ एषा ज्ञान परंपरा आगता। सा संस्कृतिः कुत्र अस्ति? भारतीय जीवन पद्धत्याम् अस्ति। सो यदि भारतीय जीवन पद्धतिं सम्यक् रीत्या अवलोकयति तर्हि तादृशं ज्ञानं प्राप्यते, संस्कृतिः प्राप्यते, विज्ञानं प्राप्यते, आयुर्वेदः प्राप्यते, टेक्नोलॉजी प्राप्यते। सर्वविधमपि अस्माकं भारतीय जीवन पद्धतौ एव निहितमस्ति। अतः एव अहं भारतीय जीवन पद्धतिः इति एकं विषयं चितवान्। उदाहरणानि अपि वदामि अहं, यतः वयं पश्यामः प्रायः 15 अथवा 20 वर्षेभ्यः पूर्वं, बहु पुरातनं न वदामि, 15 अथवा 20, 15 to 20 इयर्स् पूर्वं पश्यामः चेत् वयं यदा दन्तधावनं कुर्मः स्म अथवा अस्माकं पिता वा अथवा प्रपितामहः पितामहः एते सर्वेपि दन्तधावनार्थं कस्य उपयोगं कुर्वन्ति स्म? दन्तधावनार्थं कोल्गेट इत्यादीनाम् उपयोगं तु न कुर्वन्ति स्म। गृहेषु यद् निम्बं भवति अथवा काष्ठं, ज्वलितं काष्ठं यद् भवति तद्वारा यद् आगच्छति अंगार, तस्य उपयोगं कुर्वन्ति स्म। अथवा लवणं स्वीकृत्य दन्तधावनादिकं कुर्वन्ति स्म। सो एते विचाराः कथम् आगताः जीवनपद्धतौ इति चेत् आयुर्वेदात् आगताः एते विषयाः। आयुर्वेदे उच्यते प्रातः काले उत्थानात् परं कदापि मुखे मधुरं न स्थापनीयम् इति वर्तते आयुर्वेदे। यदि उत्थानात् परं मधुरं स्थाप्यते तर्हि अवश्यं दन्ताः नश्यन्ति। परं वयं किं कुर्मः? अन्यविध कंपनी जनाः आगतवन्तः, आरम्भे एतादृशं निम्बवृक्षस्य उपयोगः न करणीयः, तेन दन्ताः नश्यन्ति इत्यादि उक्त्वा किं कृतवन्तः? कोल्गेट इत्यादि मधुराणि दत्तवन्तः। वयं प्रतिनित्यं मधुरं स्वीकृत्य दन्तधावनं कुर्मः। तेन अद्यतन जनरेशन यदस्ति तेषां दन्ताः कथं भवन्ति? इवन् मामपि गृहीत्वा अस्माकं दन्ताः तथा सदृढाः न सन्ति। परम् अस्माकं ये ग्रामीणाः जनाः सन्ति, ये जनाः एतेषाम् उपयोगं न कुर्वन्ति, तादृश जनानां दन्तान् पश्यन्तु, ये च 80 वयस्काः भवन्ति। 80 वयस्काः सन्तोपि तेषां दन्ताः अत्यन्तं सदृढाः भवन्ति। सो कथम् एतत् जातम् इति चेत् ते यथा आयुर्वेदादिषु उक्तमस्ति, प्रातः दन्तधावनार्थं कीदृशस्य इत्युक्ते तिक्तपदार्थयुक्तः यः भवति तादृशस्य उपयोगः करणीयः। तच्च कुत्र लभ्यते इत्युक्ते यद् निम्बवृक्षः भवति तो तस्मिन् भवति।
सो तादृश उपयोगं कुर्मः चेत् अस्माकं दन्ताः अपि रक्षिताः भवन्ति। कथम् एतद् आयुर्वेदस्य विषयान् कथं जानन्ति एते इति चेत् जीवनपद्धतौ आगतमस्ति। ज्ञानपरम्परां जीवनपद्धतिं प्रति आनीतवन्तः अस्माकं पूर्वजाः। एवमेव 20-25 वर्षेभ्यः पूर्वं गच्छामः चेत् यदि इदानीं गर्भिण्यः स्त्रियः भवन्ति तेषां डिलिवरी इत्यादि भवति, सम्पूर्णं नार्मल डिलिवरी भवति स्म। नार्मल डिलिवरी अनन्तरं कथं भवति तत्र एमबीबीएस डॉक्टर न भवति स्म। प्रायः अस्माकं पितामहं वा अथवा पितरं वा पृच्छामः चेत् ते वदन्ति गृहस्य पार्श्वे काचित् वृद्धा भवति स्म। इदानीमपि क्वचित् ग्रामेषु स्यात्, वृद्धा भवति स्म। सा वृद्धा आगत्य यदा डिलिवरी सन्दर्भः भवति तस्मिन् समये आगत्य सा सुखेन नार्मल डिलिवरी कृत्वा गच्छति स्म। प्रायः वयं श्रुतवन्तः स्याम। परं या वृद्धा अस्ति सा कदापि जीवने शालां न गतवती, तादृशी वृद्धा नार्मल डिलिवरी करोति स्म। इदानीं एमबीबीएस भवन्ति, एमडी भवन्ति, तादृशाः अपि नार्मल डिलिवरी कर्तुं समर्थाः न भवन्ति, कष्टम् अनुभवन्ति। सिजरिन् कारयन्तु इति पेशेंट यः भवति तस्य वदति चेदपि, या प्रेग्नेंट लेडी भवति सा अहं नार्मल कर्तुम् इच्छामि इति वदति चेदपि तेषां धैर्यं न भवति। तादृशं शिक्षणम् अस्ति इदानीन्तन शिक्षणं। परं आयुर्वेदेषु यथा उक्तमस्ति तथा तस्य जीवनपद्धतिं प्रति आनीतवन्तः इत्यतः कथं भवति। पुनः पश्यन्तु, याः गर्भिण्यः स्त्रियः भवन्ति तेषां पुत्र अथवा पुत्री वा जननात् परं, डिलिवरी परं तेषां जीवनक्रमः कथं भवेत् तत् सर्वमपि ताः महिलाः जानन्ति, याश्च अनक्षरस्थाः सन्ति। किं किं खाद्यं, किं किं पेयम्, एतत् सर्वमपि अत्यन्तं सुष्ठुरीत्या जानन्ति। किं खादन्ति चेत् ज्वरः आगच्छति, किं खादन्ति चेत् शीतं भवति, उदरस्य कृते किम् अपेक्षितं भवति, एतत् सर्वविषयमपि समीचीनरीत्या जानन्ति स्म। अतः एते विषयाः, एतान् विषयान् कथं ते ज्ञातवन्तः? आयुर्वेदात् ज्ञातवन्तः। आयुर्वेदं कथं पठितवन्तः वा? न, अपितु परम्परागत जीवन पद्धतिः नित्य जीवने अस्ति। पुनः पश्यन्तु कथम् अस्ति अस्माकं भारतीय जीवन पद्धति इत्युक्ते, यदा बाह्यात् जनाः केऽपि आगच्छन्ति पादप्रक्षालनार्थं जलं यच्छन्ति खलु। इदानीं तु तथा स्थितिः अपि नास्ति। प्रायः पादप्रक्षालनार्थं जलं यच्छन्ति। सो पादं प्रक्षाल्य अन्तः प्रविशेयुः। किं कृतवन्तः वयं करोना काले तु पादः नास्ति, सम्पूर्ण शरीरमेव फेनकद्वारा रगडो बहुत बार रगडो, तथापि परस्परं स्पर्शः अपि न भवति। तथा परम् अस्माकं भारतीय जीवन पद्धतिः अस्ति, यदि बहिः गच्छति तर्हि आगमनानन्तरं हस्तपादमुख प्रक्षालनं कृत्वा एव प्रवेशं कुर्यात्। अन्यथा लघु लघु कीटाः पादेषु हस्तेषु लग्नाः भवन्ति। यद् वैरस् इत्यादि वयं बैक्टीरिया वैरस् इत्यादि वदामः ते सर्वेपि अवश्यम् आगच्छन्ति एव। परं ते वैरस् बैक्टीरिया आगच्छन्ति इति न उक्तवन्तः। संस्कृतिः इति पाठितवन्तः, जीवन पद्धतिः इति पाठितवन्तः। सो तस्य पृष्ठभागे वैज्ञानिकता अपि अस्ति। सो वैज्ञानिकतां विहाय भारतीय जीवन पद्धतिः कदापि नास्ति। पश्यन्तु कीदृश सुभाषितानि, कीदृश वाक्यानि अस्माकं भारतीय जीवन पद्धतौ सन्ति इति। यथा कदाचित् अहम् एतद् दृष्टवान्, नाम ऋग्वेदस्य मन्त्रः समानी व आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा सुसहा सति इति।
कथमस्ति पश्यन्तु, समानिव आपूति समान हृदयानि वः। सर्वेषाम् इदानीं वैश्विक स्तरे वयं पश्यामः तर्हि एतस्य आवश्यकता अस्ति अधुना। विश्वे किमर्थं संघर्षाः जायन्ते, संघर्षाः किमर्थं जायन्ते, युद्धानि किमर्थं जायन्ते, एतादृशी भावना नास्ति। समाना हृदयानि वः, अस्माकं हृदयानि समानानि न सन्ति। अत एव खलु एवं रीत्या युद्धानि चलन्ति, अत एव खलु एवं संघर्षाः चलन्ति। तदर्थमेव इदानीं विश्वस्तरे वैश्विक नायकाः सर्वेपि वदन्ति भारतमेव नेतृत्वं वहतु। यतः भारतम् यदस्ति, कदापि अस्माकं हिस्ट्री पश्यामः चेत् भारतं कदापि अन्य देशस्य उपरि आक्रमणार्थम् एवमेव कदापि न गतम्। अस्माकं हिस्ट्री मध्ये अन्ये देशाः सर्वेपि भारतस्य उपरि शतशः सहस्रशः वारम् आक्रमणं कृतवन्तश्चेदपि भारतम् अद्यावधि पश्यन्तु, अत्यन्तं प्राचीनं राष्ट्रम् अद्यावधि तिष्ठति। तथापि एकस्यापि राष्ट्रस्य उपरि स्वयं स्वप्रेरणया आक्रमणं वा युद्धं वा कदापि न कृतं भारतम्। किमर्थम् एतादृशमस्ति राष्ट्रमेतत्? किमर्थम् अन्ये बहवः एतस्य उपरि आक्रमणं कृतवन्तश्चेदपि अन्य राष्ट्राणाम् उपरि किमर्थम् एतद् राष्ट्रम् आक्रमणं न करोति? यतः अस्माकं संस्कृतिः अस्ति, अस्माकं जीवनपद्धतिः अस्ति। कीदृशी जीवनपद्धतिः? वसुधैव कुटुम्बकम्। वयं सर्वेपि भ्रातरः स्मः। केषाम् उपरि वयं युद्धं कुर्मः? अस्मदीयाः एव सन्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। इयमेव खलु अस्माकं संस्कृतिः, इयमेव खलु अस्माकं पद्धतिः। सो एतादृश जीवन पद्धतिं मनसि निधाय वयं जीवनयापनं कुर्मः। नित्यजीवने एतादृश विषयाः सन्ति। पार्श्ववर्ती अपि अस्मदीयः, स कदाचित् मम कृते कष्टं दत्तवान्, मम कृते किमपि कृतवान् चेदपि पश्यन्तु कथम् अहम् उदाहरणं वदामि। कदाचित् महिलानाम् उदाहरणानि स्वीकुर्मः चेत् पार्श्ववर्तिन्यः महिलाः भवन्ति, कदाचित् प्रतिनित्यं कलहं कुर्वन्ति। तां दृष्ट्वा एषा सर्वदा किमपि तर्जनं करोति, निन्दनं करोति। परं यदा कष्टम् आगच्छति, कष्टकाले सा पतति, तदा यदि गत्वा पृच्छति एवं कष्टमस्ति इति चेत् सा अवश्यं साहाय्यं करोति। तादृशं वयं बहुविध उदाहरणानि पश्यामः। तर्हि एतादृशी मानसिकता कुतः आगता इति चेत् भारते सा संस्कृतिः अस्माकं पूर्वजाः पाठितवन्तः सन्ति। या संस्कृतिः पाठिता अस्ति, नित्य जीवने सा संस्कृतिः आगता अस्ति। अत एव वयं कदाचित् परिवर्तयितुम् इच्छामः चेदपि परिवर्तनं न भवति। पश्यन्तु, बहवः वदन्ति कथम् इत्युक्ते व्यावहारिकजीवनं कुर्युः, व्यावहारिकजीवनं कुर्युः इति वदन्ति चेदपि अस्माकं हृदये तु तथा न आगच्छति। मानसिकरूपेण भवितुम् इतः बहिः भवति, व्यावहारिकं जीवनं भवेत् इति। कदाचित् मार्गे गच्छन्तः भवामः, कश्चन अत्यन्तं दरिद्रः वा अथवा कश्चन तादृशः रुग्णः वा कोऽपि अस्ति, तं दृष्ट्वा मनः अनुक्षणं व्यावहारिकतां विस्मरति। अरे तस्य कृते किमपि साहाय्यं कुर्यामहं, स कष्टे अस्ति। पश्यन्तु तस्य स्थितिः कीदृशी अस्ति, उत्थातुं न शक्नोति सः, मत्तः किमपि कर्तुं शक्नुयां वा इति विचारः आगच्छति खलु। एषा एव खलु भ्रातृत्वम्। अत एव भारतं, भारतीय जीवन पद्धतिः अस्ति, एषा जीवन पद्धतिः, संस्कृतिः कुत्रापि प्राप्तुं न शक्यते, समग्रे विश्वे एव। अत एव
वयं कदापि भारतीयाः कदापि अन्येषां कृते भवान् भारतीय पद्धतिम् अनुसरतु, भवान् भारतीय संस्कृतिम् अनुसरतु इति बलात् कमपि वयं न वदामः। यथा प्रायः अन्य संस्कृति जनाः वदेयुः बलात् भवान् अत्र आगच्छतु, अस्माकं संस्कृतिं पालयतु इत्यादि। परं भारतीय जीवन पद्धतिं ये जानन्ति, संस्कृतिं ये जानन्ति, ते कदापि बलात् भवान् अत्रैव भवेत्, एतस्यैव देवस्य पूजां कुर्यात्, एवमेव भवान् कुर्यात् इति नियमं कदापि न करोति। अरे भवान् अपि अस्मदीयः एव अस्ति भो, भवान् तत् पठति वा पठतु, एतत् पठति वा एतत् पठतु। अत एव पश्यन्तु, अस्माकं भारतीय ज्ञानपरम्परायां वेदान्तं स्वीकुर्वन्ति चेत् वेदान्तस्यैव पुनः बहुविध प्रकाराः, अद्वैत वेदान्त, द्वैत वेदान्त, विशिष्टाद्वैत वेदान्त, शक्ति विशिष्टाद्वैत वेदान्त, एवं विभिन्न शाखाः सन्ति। परस्परं शास्त्रार्थं कुर्वन्ति, परं सर्वदेव नमस्कार केशवं प्रति गच्छति, अन्ततो गत्वा तेषां लक्ष्यं तु तदेव अस्ति। तो ते तथा वदन्ति इति मत्वा बलात् एवं आकर्षणम् इति नास्ति। सो एवं मिलित्वा सह जीवनं, सर्वैः सह मिलित्वा जीवनं करणीयं, सर्वैः सह भूत्वा जीवनं करणीयम्। प्रकृतौ विद्यमान प्रकृतिः या अस्ति, प्रकृत्याः आस्वादनं करणीयं, प्रकृत्या सह जीवनं करणीयम् इति अस्माकं जीवनपद्धतिः दर्शयति। कथं प्रकृत्या सह जीवनं करणीयमिति पद्धतिः दर्शयति? चिन्तयन्तु, प्रति ग्रामं प्रति नगरं यत्र इदानीमपि तादृश भारतीय जीवन पद्धतिम् अनुसृत्य जीवन्ति, तादृश जनानां परितः तादृश समाजं परितः विभिन्न वृक्षाणां पूजनं भवति खलु। वृक्षाणां पूजनं, वृक्षेषु किम् अस्ति भो, देवता अस्ति वा? वृक्षेषु देवता अस्ति, कथम् अस्ति, देवता का भवति? अस्मान् ये रक्षन्ति, याः रक्षन्ति ताः एव देवताः खलु। सो अतः अश्वत्थवृक्षः भवितुमर्हति, निम्बवृक्षः भवितुमर्हति, पलाशवृक्षः भवितुमर्हति। एतेषां कार्यं किम् इत्युक्ते, यावद् एते ऑक्सीजन यच्छन्ति तावद् ऑक्सीजन अन्य वृक्षेभ्यः न प्राप्यते, अतः एव देवतुल्यं मन्यन्ते जनाः। सो अत्र बहवः मौढ्यमिति चिन्तयन्ति, वृक्षाणां परितः भ्रमणम् इत्यादि मौढ्यमिति चिन्तयन्ति। परम् इदानीन्तन विज्ञानं वदति, यदि अश्वत्थवृक्षाणां परिक्रमणं कुर्वन्ति तर्हि देहे कदाचित् दोषाः सन्ति, रोगाः सन्ति, तर्हि ते रोगाः नश्यन्ति। कथं नश्यन्ति रोगाः? कथं नश्यन्ति रोगाः इति पृष्टे सति रोगानाम् उद्भवस्य कारणानि सन्ति। कानि इत्युक्ते, वात पित्त कफ, एते त्रिमलाः त्रिदोषाः ये सन्ति, एतेभ्यः एव जायन्ते रोगाः। तर्हि तद् सर्वमपि समीचीनं भवति, रोगाः अपि न भवन्ति। अतः अश्वत्थवृक्षं परितः यदा भ्रमणं कुर्वन्ति, तादृश वातावरणेन सह भवन्तः यदि जीवनं यापयन्ति, तर्हि ऑक्सीजन प्रमाणं यदि शरीरे अधिकं भवति तर्हि रोगाः अपि नश्यन्ति। एवमेव जीवनपद्धतिः इति यदा वदामः तदा अस्माकं दिनचर्या अपि ज्ञातव्या भवति। कथम् आसीत् अस्माकं दिनचर्या? पश्यन्तु, भारतीय दिनचर्या कथम् आसीत् इत्युक्ते, प्रातः सूर्योदयात् पूर्वमेव उत्थानं, ब्राह्मी मुहूर्ते उत्तिष्ठेत् खलु। यः जीवनं सुन्दरं कर्तुम् इच्छति, जीवने किमपि साधयितुम् इच्छति, अत्यन्तम् उत्कृष्टं जीवनं कर्तुम् इच्छति, तर्हि ब्राह्मी मुहूर्ते उत्तिष्ठेत्, सूर्योदयात् पूर्वम् उत्थानं कुर्यात्। उत्थानानन्तरं
कतिपय आसनादिकमपि करणीयं, केवलम् उत्थानं कृत्वा एवमेव कार्यार्थं गच्छामि इति न। सामान्यरूपेण उत्थानात् परम् अनुक्षणम् इदानीमपि बालाः वदन्ति कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले स्थिता गौरी, प्रभाते करदर्शनम् इति। एवं रीत्या वयं श्लोकान् पाठयामः। अत्र किं वैज्ञानिकता अस्ति वा इति चेत् अवश्यम् अस्ति। यदा वयं निद्रां कुर्मः, न्यूनात् न्यूनं 6 घण्टा अथवा 8 घण्टां निद्रां कुर्मः रात्रौ, सम्पूर्णम् अस्माकं स्थितिः कीदृशी भवति इत्युक्ते निद्रा समाधि स्थितिः इति उच्यते योगे। सो तादृश स्थितौ भवामः। अस्माकं मनः अपि प्रायः शान्तता रूपेण भवति, चञ्चलं न भवति, किमपि विकाराः न जायन्ते। तादृश ध्यान स्वरूप निद्रां यदा कृत्वा उत्थानं भवति, तदा हृदये अक्षिणी च तेजः भवति। यः तेजः भवति, सः यद् तेजः भवति तद् बहिः न गच्छेत्, व्यर्थतां न गच्छेत्। अतएव वयं प्रातः उत्थानात् परं यदि वयं हस्तयोः दर्शनं कुर्मः, तर्हि तत् तेजः केवलं पश्यन्तु, यदा ध्यानं कुर्वन्ति खलु, 5 निमेषात्मकं ध्यानं कृत्वा यदा नेत्रम् उद्घाटयन्ति, हस्तौ पुरतः भवतः, तर्हि 5 निमेष ध्यानात् परं तेजप्राप्तिः भवति। तत् तेजः पुनः अस्माकं हस्ततः शरीरं प्रति गच्छेत् इति यदि वयं चिन्तयामः, तर्हि 6 घण्टां 8 घण्टां निद्रां कृत्वा यत् तेज प्राप्नुमः, तर्हि तद् व्यर्थतां किमर्थं गच्छेत्? अतएव प्रातः हस्तदर्शनं करणीयं। तेन पुनः अस्माकं तेजः अस्मासु एव प्रवहेत्, व्यर्थतां न गच्छेत् इति वैज्ञानिकता अपि अस्ति अत्र। एवं वयम् अत्र भारतीय जीवनपद्धतौ प्रत्येकमपि एकैकमपि विषयं स्वीकुर्वन्तु, एकैकोऽपि विषयः वैज्ञानिकतायाः आधारेणैव अस्ति। कथं भोजनं कथं कुर्यात्, प्रातः किं भोजनं कुर्यात्, मध्याह्ने कथं भोजनं कुर्यात्, रात्रौ कथं भोजनं कुर्यात्, एतादृशविषयेषु अपि उक्तवन्तः। प्रातः इदानीन्तन भोजनस्थितिः, भोजनव्यवस्था, अनन्तरम् अस्माकं भारतीय भोजनव्यवस्था सम्पूर्ण विपरीतमेव अस्ति। यतः प्रातः भोजनं कुर्यात्, कथम् इत्युक्ते भूरिशः सम्यक् रीत्या भोजनं कुर्यात्। तदपि कस्मिन् समये कुर्यात्? प्रातः 6 वादनतः 8 वादनाभ्यन्तरे भोजनं कुर्यात्। सूर्योदयात् परं 8 वादनात् पूर्वं भोजनं यदि कुर्वन्ति, तर्हि जीर्णशक्तिः भवति। तस्मिन् समये जठराग्निः यः भवति अत्यन्तं तीक्ष्णः भवति। यतः उत्थानमपि तदा भवेत्। ब्राह्मी मुहूर्ते उत्थानं भवति चेदेव जठराग्नि तीक्ष्णा भवति। 7 वादने उत्थानानन्तरं पश्यामः चेत् जठराग्नि मन्दा एव भवति। अतः ब्राह्मी मुहूर्ते उत्थाय योगासनादिकं कृत्वा 6 वादनपर्यन्तं यदि वयं पश्यामः, जठराग्निः तथा तीव्रा भवति, किमपि भोक्तव्यमेव इति इच्छा भवति। तस्मिन् समये यदि भोजनं कुर्वन्ति, सम्यक् रीत्या भोजनं कुर्यात्। अत एव उच्यते प्रातः भोजनं यदस्ति युवराज भोजनम् इति उच्यते। युवराजः यथा भवति, स युवराजस्य शक्तिः भवति, सो तद्वत् भोजनं कुर्यात्। मध्याह्न भोजनं कथं कुर्यात्? मध्याह्न भोजनं 1 वादनतः 2 वादन अभ्यन्तरे मध्याह्न भोजनं कुर्यात्। तदपि कथं कुर्यात्? मध्याह्न भोजनं वृद्ध महाराजः यथा भवति तथा भोजनं कुर्यात्। रात्रि भोजनं कथं कुर्यात्? रात्रि भोजनं भिक्षुक भोजनं कुर्यात्। भिक्षुकस्य समीपे किंचिदेव अवशिष्टं भवति, अतः
स यावद् प्राप्यते किञ्चित् अन्नं प्राप्यते तावदेव भोजनं करोति। यतः रात्रौ कार्याणि न भवन्ति, प्रातरारभ्य वयं निरन्तरं कार्याणि कुर्मः, रात्रौ शान्तता भवति, कार्याणि कृत्वा शान्ताः भवामः, ततः परं भोजनं कृत्वा केवलम् उपवेशनं भवितुमर्हति, अध्ययनं भवितुमर्हति, किञ्चिदेव इतस्ततः अटनं भवितुमर्हति, ततोपि अधिकं किमपि न भवति। अतः रात्रौ यदि अधिकं भूरिशः भोजनं कुर्मः तर्हि किं भवति स्थितिः? जीर्णं न भवति, जीर्णप्रक्रिया न चलति, अनन्तरं रोगाः उत्पद्यन्ते, फैटनेस अधिकं भवति, पुनः जिम इत्यादि गच्छन्ति, बहुविध प्रयासान् वयं कुर्मः तथापि न्यूनता न भवति। अत एव भारतीय जीवन पद्धतिः अत्यन्तं वैज्ञानिकी जीवन पद्धतिः अस्ति। एवं एतादृशी जीवन पद्धतिः आगच्छेत्, पुनः आनेतव्या अस्ति। तदर्थमेव राष्ट्रीय शिक्षा नीतौ एतादृश अनेके विचाराः उक्ताः सन्ति। तत्र केवलं हिंट्स् मात्रमेव दत्तमस्ति। आयुर्वेदः पुनः आनेतव्यः, आयुर्वेदद्वारा एव जीवनमस्ति। आयुर्वेदं यदि न आनयामः तर्हि किं भवति? शुगर एकवारम् आगच्छति चेत् मरणपर्यन्तं न गच्छति। परम् अस्माकं भारतीय वैदिकीय पद्धतौ तथा तु नास्ति एव खलु। पथ्यम् आचरन्ति चेत्, पथ्यं यद्भवति तस्य आचरणं कुर्वन्ति चेत् शुगर वा भवतु यत्किमपि वा भवतु किञ्चित् कालं तिष्ठति, पथ्यस्य आचरणं कुर्वन्तु न भवति। तथा अस्माकं जीवनपद्धतिः अनन्तरं वैज्ञानिकता अस्ति। परम् अत्र पश्यन्तु कथमस्ति इत्युक्ते, वैदेशिकजीवनपद्धतिः कथमस्ति, प्रातःकाले तेषां समीपे किमपि भोजनव्यवस्था न भवति इत्यतः ब्रेड् इत्यादि खादन्ति, ब्रेड् पिज़्ज़ा इत्यादि खादन्ति। परम् अस्माकं दुर्दशा काः अस्ति इति न ज्ञायते। प्रातः उत्थाय शिशूनां कृते, बालानां कृते ब्रेड् भोजयन्ति, अनन्तरं बिस्कुट् इत्यादि भोजयन्ति। एतस्य आवश्यकता कुत्र अस्ति? यत्र आहारस्य दुर्लभता अस्ति, यत्र आहारः न प्राप्यते तत्र कुर्वन्ति चेत् समीचीनम्। अत्र तु भारतदेशे वैविध्यमयं राष्ट्रं, विविधरूपेण आहारपदार्थाः उपलभ्यन्ते। अत्र तावत् तादृशं कुर्वन्ति, तेन किं भवति? तत्र केमिकल्स् इत्यादि युक्तानि भवन्ति। तादृशं भोजनं कृत्वा शरीरं सर्वमपि नश्यति। इदानीं तु कदाचित् अस्माकं विश्वविद्यालये केचन बालाः भवन्ति, इदमिदानीं प्राक्शास्त्री इत्यादिषु प्रविष्टाः सन्ति, तेषां शुगर् अस्ति। प्राक्शास्त्री प्रविष्टा इत्युक्ते 18 वयः, केवलं 18 वयसि शुगर्। तर्हि जीवनं कथम्? किमर्थम् एवम् अस्ति स्थितिः इत्युक्ते, जीवनपद्धतिं न जानन्ति। वयं सर्वं जीवनपद्धतिं विस्मृतवन्तः। जीवनपद्धति यथा कथञ्चित् जातमस्ति। मार्केट् मध्ये यद्यद् लभ्यते, कुर्कुरे लब्धं खादतु, चिप्स् लब्धं खादतु, यत्किमपि शरीरम्, अनन्तरं यत् शरीरं डस्ट्बिन् इव अभवत् अस्माकं। डस्ट्बिन् मध्ये यथा वयं सर्वम् अनपेक्षितं सर्वं क्षिपामः, तद्वत् यद्यद् दृश्यते तत् सर्वमपि टेस्ट् पश्यामः। अनन्तरं स्वयं न खादति, अन्येभ्यः अपि रुचिः अस्ति चेदपि तस्य एतत् सम्यक् अस्ति, पश्यतु एकवारं टेस्ट् पश्यतु इति। तन्मध्ये तादृश केमिकल् स्थापयन्ति, येन एकवारं खादितं चेत् पुनः न त्यक्तव्यम्, अडिक्ट् भवेत्। तद्वत् काफी, टी इत्यादिषु अपि तथैव भवति। कतिचन आपणाः भवन्ति, पश्यन्तु कथं कुर्वन्ति इत्युक्ते, बिस्नेस् कथं कुर्वन्ति इत्युक्ते, किञ्चित् तत्र केमिकल् योजनं कुर्वन्ति। तद् वस्तुतः शरीरस्य कृते हानिं जनयति। तादृश केमिकल् योजनेन स्वादः तथा भवति, तादृश स्वादः अन्यत्र न उपलभ्यते एव। अत एव केचन तत्र यद् लभ्यते अन्यत्र कुत्रापि न लभ्यते, तत्र गन्तव्यम् इति
निर्दिष्टस्थानेषु गच्छन्ति। वस्तुतः तत्र केमिकल एव भवति, अतः शरीरस्य हानिः भवति, आरोग्यं नश्यति। गृहे यद् कुर्वन्ति तदेव वस्तुतः यद् क्षीरम् अस्माकं पाकेट् मध्ये यद् क्षीरम् आगच्छति तत्रैव बहुविध केमिकल अस्ति, पुनः तद्वारा निर्मितं, तत्र पुनः विविध पौडर्स् इत्यादि योजितं कॉफी टी इत्यादि वयं पिबामः, तर्हि शरीरं तु अवश्यं नश्यति एव। अत एव कथं जीवनं यापनीयं, किम् अपेक्षितं, किं न अपेक्षितम् इति अस्माभिः स्पष्टं ज्ञातव्यं भवति। भारतीय जीवन पद्धति अपि तथैव आसीत्। चाणक्यस्य विषये वयं बहुवारं शृणुमः। चाणक्यः एवम् आसीत्, तथा आसीत्, सः एकं साम्राज्यमेव निर्मितवान् इत्यादि वयं शृणुमः। तस्य जीवनशैली कथम् आसीत् पश्यन्तु। एकस्य साम्राज्यस्य निर्माता चाणक्यः कुत्र वसति स्म? अत्यन्तं लघु कुटीरे वासं करोति स्म। अतः एकवारं कदाचित् चोरः, एषः मन्त्री अस्ति, साम्राज्यं बृहत् साम्राज्यम् अस्ति, मन्त्री अस्ति, एतस्य समीपे किमपि प्राप्यते इति मत्वा तत्र प्रविशति। चाणक्यस्य रात्रौ सः द्रष्टुं गच्छति। मन्त्रिणः गृहम् अत्यन्तं कुटीरं तद्दृष्ट्वा चोरः अपि, अरे एषः मन्त्री अस्ति, एवं जीवति वा इति दृष्ट्वा किमपि चौर्यं करणीयं खलु इति कष्टेन सः पश्यति चेत् किमपि नास्ति तस्य गृहे। अरे किं वा करोमि इति मत्वा सः तूष्णीं गच्छति इति, अथवा किमपि कम्बलं किमपि स्वीकृत्य गच्छति इति। सो तथा जीवनपद्धतिः आसीत्। अपेक्षा एव नास्ति। अस्माकं जीवनपद्धतिः यावद् अपेक्षितं तावदेव स्वीकरोतु। इदानीन्तन जीवनपद्धतिः कथमस्ति? अपेक्षितं वा न जानामि, परं तस्य गृहे अस्ति वा, मम गृहे अपि आवश्यकं। सः स्वीकृतवान् वा, अहमपि स्वीकुर्याम्। सः ऐफोन स्वीकृतवान्, अहमपि ऐफोन स्वीकुर्याम्। किं कुर्वन्ति ऐफोन स्वीकृत्य इति तु न जानामि। यः सामान्य एंड्रॉइड मोबाइल भवति तन्मध्येपि केवलं वाट्सएप, फेसबुक, फोन इन्कम् एतावत् करोति। सोऽपि ऐफोन स्वीकृत्य किं करोति इत्युक्ते पुनः तानि एव कार्याणि। आवश्यकता अस्ति वा इति तु न ज्ञायते। एवं जीवन स्थितिः अभवत् अस्माकं भारते। अथवा ऐफोन स्वीकृतवान्, किमपि उद्देश्यमस्ति, आवश्यकता अस्ति, तादृशं कार्यं करोति एषः, स्वीकृतवान्, उत्तमं, स्वीकरोतु। नाम कथं भवति इत्युक्ते उदाहरणं वदामि। यात्रां कुर्वन्ति चेदेव लगेज इत्यादि रेडी कुर्वन्ति खलु। लगेज कदा रेडी कुर्वन्ति? कुत्रचित् यात्रा करणीया अस्ति, तदा एव लगेज इत्यादि सिद्धं भवति। परं यात्रा नास्ति तथापि लगेज सिद्धं करोमि। किं वदन्ति जनाः? मूर्खः अस्ति एषः, एवमेव सर्वं सज्जीकृत्य स्थापितवान् अस्ति, बैग् कुत्रापि न गच्छति, परं लगेज कृत्वा स्थापयन् अस्ति इति वदन्ति। तद्वत् अस्माकं जीवनशैली अभवत्। इदानीं जीवनपद्धतिः एवम् अभवत्। भारतीयतां विस्मृतवन्तः इत्यतः जीवनपद्धतिः अत्यन्तं सरल जीवनपद्धतिः, सहज जीवनपद्धतिः या आसीत्, सा जीवनपद्धतिः सहज जीवनपद्धतिः नास्ति इदानीं। यतः विदेशीयं यद्यद् वयं पश्यामः तत्सर्वमपि वयम् अनुकुर्वन्तः स्मः। मार्केट् मध्ये यद्यद् आगच्छति तत्सर्वमपि अनुकुर्वन्तः स्मः। अनुकरणेन किं भवति? वैदेशिकाः भारतीय जीवनशैलीं, भारतीय जीवनपद्धतिम् अनुसर्तुम् आगच्छन्ति। वयं किं कृतवन्तः? अस्माकम् अत्यन्तम् उन्नत जीवनपद्धतिं, पराकाष्ठां जीवनपद्धतिं विस्मृत्य वैदेशिक जीवनपद्धतिम् अनुसर्तुं यतमानाः स्मः। तदेव श्रेष्ठमिति मन्यमानाः स्मः। कथं स्थितिः अस्ति इत्युक्ते, कदाचित् फेसबुक इत्यादिषु आगच्छति, अथवा वयं बहिः गच्छामः चेदपि, मॉल्स इत्यादि गच्छामः चेत् तत्र पश्यन्तु वस्त्राणि कथं भवन्ति इत्युक्ते, वस्तुतः वयं जीवने दृष्टवन्तः ये भिक्षुकाः धरन्ति, तादृश भिक्षुकाः यद् कर्तितं सर्वमपि भवति, तादृशं सर्वमपि जीन्स पैंट इत्यादि
सर्वमपि नष्टं विनष्टं भवति, तद् माल् मध्ये स्थापयन्ति, तस्य धनं 2000 भवति, 2000 भवति, तद् स्वीकर्तुं जनाः गच्छन्ति। अथवा समीचीनं जीन्स् स्वीकृत्य तद् कर्तनं कुर्वन्ति, कर्तनं कृत्वा धरन्ति। एवं रीत्या स्थितिः अभवत्। कुत्र गच्छन्तः स्मः वयम्, अस्माकं जीवनलक्ष्यं किम् अस्ति, अथवा संस्कृतिं कुत्र नयन्तः स्मः इति वयम् अजानन्तः यत्किमपि कुर्वन्तः स्मः। दिशा का अस्ति, किम् अस्ति लक्ष्यम्, एतादृशं धरामः चेत् किं भवति इति किमपि सर्वमपि त्यक्तवन्तः। यथा बाह्याः तदाचरन्ति, अस्माभिः आचरणीयम्। एवं रीत्या मानसिकता आगता अस्ति। यद्यद् वयं पश्यामः तत्सर्वमपि अनुसरन्तः स्मः, विवेकहीनता अभवत्, विवेकशून्यता जाता अस्ति। अतः किम् अपेक्षितं, किं नापेक्षितं, किं वक्तव्यं, किं न वक्तव्यम् इत्यादि विवेकता संपूर्णतया विनष्टा अस्ति। तेन कारणेन जनाः दुःखिनः जायमानाः सन्ति जीवने। अनपेक्षितं सर्वमपि यदा वयं चिन्तयामः तर्हि किं भवति, जीवने सुखं कुत्र भवति, सुखस्य निमित्तमपि किञ्चित् भवेत् खलु। यदा जीवनं सरलं सहजं भवति तर्हि जीवने आनन्दः सुखं च तिष्ठति। जीवनं तथा क्रिटिकल कुर्मः तर्हि जीवने आनन्दः सुखं च कुत्र भवति, तत्तु कष्टमेव खलु। एवं पश्यन्तु, अस्माकं धर्मशास्त्रे वेदेषु इत्यादिषु च बहुत्र उक्तमस्ति, अस्माकं जीवनस्य लक्ष्यमस्ति, जीवनपद्धतिः कथं भवेत् इति चेत् धर्म अर्थ काम मोक्ष एते ये चत्वारः पुरुषार्थाः सन्ति, एतेषां प्राप्तये एव भवेत्, एतेषां प्राप्तये भवेत्। पुनः एकैकं प्राप्तुं न, पृथक् पृथक् रूपेण एकैकं प्राप्तुं न, अपितु परस्परं पूरक रूपेण प्राप्तव्यम्। धर्मं विना अर्थस्य प्राप्तिः न भवेत्, एवं धर्मं विना कामस्य प्राप्तिः न भवेत्। सर्वमपि एकैकस्य पूरकं भवेत्, तदा एव जीवनपद्धतिः समीचीना भवति, राष्ट्रं सम्यक् भवति, समृद्धं भवति, समाजः समीचीनः भवति, सर्वेषां रक्षणं भवितुमर्हति। अन्यथा धर्मं त्यक्त्वा अर्थसञ्चयः भवति, अर्थस्य नाशविनियोगः वा भवति, तर्हि स्थितिः कीदृशी भवति। सर्वत्र कथंचित् लुण्टकाः अधिकाः भवन्ति। इदानीं यथा उत्कोचदारिणः सन्ति, एकैकः यथेष्टं भूरिशः धनम् अर्जयति, कथम् अर्जितवान्, किं तादृशं श्रमं कृत्वा अर्जितवान् वा इति चेत् न, एकं कुत्रचित् उद्योगम् उत्तमं स्थानं प्राप्तवान्, तदनन्तरं कस्माचित् लुण्टनमेव। ये दरिद्राः ये केऽपि जनाः सन्ति सर्वेभ्यः लुण्टनं। कथम् एवं स्थितिः आगतः इति चेत् धर्मं त्यक्तवन्तः। यदि धर्मबुद्धिः अस्ति, एतद् समीचीनं कार्यम्, एतद् समीचीनं कार्यं नास्ति, अकार्यमस्ति इति यदि भावना अस्ति, हृदये तादृशी भावना, तादृशं जीवनं यदि अस्ति, तर्हि तादृश कार्यं किमर्थं करोति। अतः पुरुषार्थाः जीवने अपेक्षन्ते। अतः एव भारतीय जीवन पद्धतौ, भारतीय शास्त्रेषु एते विषयाः अत्यन्तं विशेषरूपेण उक्ताः सन्ति। चत्वारः पुरुषार्थाः सर्वैः पालनीयाः, अवश्यं जीवने भवेयुः। अन्तिमं यदस्ति मोक्षः यः अस्ति, मोक्षस्य विषये बहुधा चर्चा न क्रियते, यतः व्यावहारिकं नास्ति, सर्वैः प्राप्तुं न शक्यते। परं धर्मः अर्थः कामः, एते त्रयः ये पुरुषार्थाः सन्ति,
सर्वेणापि जनेन नित्यजीवने पालनीयमेव, तदा एव राष्ट्रं सौख्यं भवति, सुखमयं जीवनं भवति, तत्रत्य प्रजाः अत्यन्तं सुखिनः भवन्ति, सर्वेपि परस्परं सौहार्दरूपेण जीवन्ति, परस्परं भ्रातृत्व भावना भवति, जीवनम् अत्यन्तं सहजं सरलं सुखमयं च भवति। अन्यथा सर्वदा विरोधः, परस्परं द्वेषः, परस्परं निंदा एवमेव जीवनं भवति। यदि धर्मः नास्ति, क्रियमाणे कार्ये धर्मः नास्ति, धर्म प्रवृत्तिः नास्ति, तर्हि किं भवितुम् अर्हति? अकार्यमेव भवति। तर्हि परस्परं विद्वेषः एव भवति खलु। अत एव एते सर्वेपि पालनीयाः इति उच्यते। एवं अपरमपि एकं श्लोकम् अत्र अहम् उदाहर्तुम् इच्छामि। कथं भवन्ति जनाः, हितैषिणः के भवन्ति इत्यादिषु विषयेषु अत्यन्तं विशिष्टम् एतादृश विषयाः नित्यजीवने भवेयुः। राष्ट्रस्य कार्यार्थमपि आगच्छन्ति, समाजस्य कार्यार्थम् आगच्छन्ति। पश्यन्तु कथमस्ति एकः श्लोकः इत्युक्ते, परोऽपि हितवान् बन्धुः, परः अपि हितवान् बन्धुः, बन्धुः अपि अहितः परः, अहितः देहजो व्याधिः, हितमारण्यम् औषधम् इति। पश्यन्तु कीदृश सुन्दरः अस्ति, अत्यन्तं रिलेटेड अस्ति। इदानीं परोऽपि हितवान् बन्धुः, यः अस्मदीयः नास्ति, वस्तुतः स बाह्यः अस्ति, अस्मदीयः नास्ति, अस्माकं बन्धुत्वं नास्ति, परम् अस्माकं हितम् इच्छति। यथा भारतदेशः अस्ति, भारतदेशः अन्येषां राष्ट्राणां हितमेव इच्छति, कदापि तद् राष्ट्रं नश्यतु, एते जनाः नश्यन्तु इति कदापि न इच्छति। एवं अन्य राष्ट्राणि अथवा अन्ये ये जनाः सन्ति, ते अस्माकं हितम् इच्छन्ति चेत् ते बान्धवाः, ते अस्माकं बान्धवाः भवन्ति। परं बन्धुरपि अहितः चेत् परः भवति। यदि अस्माकं बन्धुः अस्ति, अस्माकं भ्राता अस्ति, अस्माकं सहोदरः अस्ति, अस्माकं कोऽपि बन्धुः अस्ति, तर्हि अस्माकं अहितम् इच्छति चेत् सः अवश्यं परः भवति, सः द्वेषी भवति। यथा इदानीं पाकिस्तान् अस्ति, पाकिस्तान् भारतात् एव पृथक् अभवत् खलु, भारतस्य एव अङ्गमस्ति खलु, भारतस्य एव सर्वमपि तत्र दीयते, सर्वमपि पाल्यते, भारतात् इत्यादि पाल्यते चेदपि परम् अहितमेव चिन्तयति। तर्हि कथं वा वयं बन्धुत्वभावनां वयम् अनुसर्तुं शक्नुमः? श्लोकं पश्यन्तु, कथा कस्मिन् काले लिखितः एषः श्लोकः खलु, जीवने आनेतव्यः। तस्य उदाहरणरूपेण वदन्ति, पश्यन्तु, अहितः देहजः व्याधिः, व्याधिः भवति खलु, रोगः देहे उत्पन्नः भवति। देहे रोगः अस्ति चेत् मदीयम् इति मत्वा वयं, मम देहे अस्ति सो मदीयम् इति मत्वा वयं हितमिति चिन्तयामः वा कदापि? रोगं न खलु। रोगः कदाचित् बहिः गच्छेत्, मम देहे अस्ति चेदपि मदीयः नास्ति, अहितं जनयति शरीरस्य, तर्हि दूरे तिष्ठेत्। परं हितम् अरण्यम् औषधम्, अरण्ये यद् औषधं भवति तद् कदापि मम सम्पर्के नास्ति, तथापि तद् रोगं निवारयति इत्यतः बन्धुः भवति। एवं जीवने एतादृश विषयाः आनेतव्याः सन्ति। भारतीय जीवन पद्धतिः समग्र विश्वस्य एका मार्गदर्शी अस्ति। अत एव इदानीं विश्वनायकाः सर्वेपि भारतीयताम् अनुसर्तुं, भारतीय जीवन पद्धतिम् अनुसर्तुं, भारतीय ज्ञानपरम्परायाः पृष्ठतः पतितवन्तः। न केवलम् इदानीं, ये केऽपि जनाः अत्र आक्रमणं कृतवन्तः इत्युक्ते अस्माभिः चिन्तनीयं, किमर्थम् आक्रमणं कुर्वन्ति भो?
इदानीं बहवः वदन्ति भारते किमपि नास्ति, तथा अस्ति, एवमस्ति, भारतस्य किमपि न, इतिहासं पठामः चेत् भारते किमपि नास्ति इति वदन्ति। अरे यत्र किमपि नास्ति इति वदन्ति चेत् किमर्थम् आक्रमणस्य आवश्यकता अस्ति? किमर्थं जनाः आक्रमणं कुर्वन्ति? कुत्रचित् अरण्ये आक्रमणं कुर्वन्ति वा केऽपि? यत्र समृद्धिः अस्ति तत्रैव आक्रमणानि भवन्ति खलु, ततः एव लुण्ठनं कुर्वन्ति खलु। इदानीं चोरः अस्ति चेत् चोरः कुत्रचित् दरिद्रस्य गृहे चौर्यं करोति वा? दरिद्रस्य गृहे कदापि चौर्यं करोति वा? भिक्षुकस्य गृहे चौर्यं करोति वा? नास्ति खलु। यः अत्यन्तं श्रेष्ठः अस्ति तस्य गृहे एव चौर्यं करोति। तेनैव ज्ञातव्यम् अस्माकं भारतम् अत्यन्तं समृद्धं राष्ट्रमासीत्, ज्ञानेनापि समृद्धमासीत्, एवमेव धनेनापि समृद्धमासीत्, सर्वाङ्गीणविकासः भारते आसीत्। अतः एव चोराः आगताः खलु, आक्रमणं कृतवन्तः, इतः सर्वं स्वीकृत्य गच्छेम इति मत्वा एव आगताः खलु। एकवारं न, शतशः वारम् आक्रमणं कृतवन्तः, तथापि भारतम् इदानीमपि समृद्धम् अस्ति। एवं भारतीय जीवन पद्धति विषये वदामः चेत् बहवः अनेके विचाराः सन्ति। एकैकमपि विषयं स्वीकृत्य वक्तुं शक्यते, परम् एकघण्टायाः समयः दत्तः इत्यतः समयेन समापयामि, अन्यथा समयस्य रक्षणमपि अस्माभिः करणीयं, समयपालनम् अस्माकं कर्तव्यं भवति। अतः अत्रैव मया विरम्यते। केऽपि विषयाः उक्ताश्चेत् क्षन्तव्योऽहं। धन्यवादाः। धन्यवादः। बहु शोभनं महोदय। तस्य जीवनस्य यदा जीवनं सम्यक् रूपेण भवति तर्हि ज्ञानमपि सम्यक् आगच्छति। यत् जीवनं सम्यक् नास्ति तर्हि तु ज्ञानमपि सम्यक् नागच्छति। कौशलं कुतः आगच्छति? यद् सम्यक् जीवनम् अस्ति तर्हि कौशलमपि आगच्छति। अद्य व्याख्यानस्य बहु शोभनम् अति उत्तमं व्याख्यानमस्ति। बहुत धन्यवादः। संस्कृतशौर्यमस्य संस्थानस्य उपरि महोदय स्नेहं सर्वदा ददातु, अग्रे आशीर्वादं ददातु। धन्यवादः। प्रणामः। धन्यवादः। नमो नमः। नमो नमः। प्रणामः।